भारतस्य ऐक्यसिद्ध्यर्थं सर्वजातीयानां सर्वधर्माणां च सामरस्यार्थं कस्याश्चित् भाषायाः आवश्यकता वर्तते। तत्र या भाषा सर्वभाषाणां जननी सा संस्कृतभाषा एव सुयोग्यतमा इति अम्बेडकरस्य उक्तिः। बाल्यकालतः अम्बेडकरस्य संस्कृताध्ययने इच्छा आसीत्, परन्तु अन्त्यजत्वात् तस्य अवसरः न लब्धः। अनन्तरकाले श्रद्धया स्वाध्यायं कृत्वा संस्कृतम् अपठत्। वस्तुतः तस्य जन्मोपनाम सक्पाल इत्यासीत्। कृष्णकेशव अम्बेडकर नाम तस्य गुरुः माध्यमिकशिक्षावसरे तस्मिन् स्निह्यति स्म। शालायां पञ्जीकरणवसरे स्व उपनाम भीमाय दत्तवान्। तेन भीमरावस्य अम्बेडकरः इति उपनाम जातम्। ततः महता परिश्रमेण अधीत्य छात्रवृत्त्यादिकं प्राप्य विदेशेषु च अध्ययनं कृत्वा भारतस्य संविधाननिर्माणसमितेः अध्यक्षः अभवत्। प्रियसंस्कृतवाग्भीमः कामं जानन् विबुधवाङ्महत्ताम् ऐच्छत्तां स्थापयितुं हिन्दीवराष्ट्रवाचपदे संस्कृतवाङ्माहात्म्यं विशदीकुर्वंस्तदा भीमरायः प्रोवाच संस्कृतावाक् भारतीयसंस्कृतेर्मूलं नैकगिरां प्रसवित्री भिन्नप्रान्तीयभारतीयानां मान्या सदैव विदुषा अर्हति नो राष्ट्रभाषात्वम्। एतानि पद्यानि प्रभाकरशङ्करजोषिवर्येण भीमायनकाव्ये प्रस्तुतानि। तत्र यथा प्रियसंस्कृतवाक् इति विशेषणं भीमरायस्य दत्तं, तत् अक्षरशः सङ्गच्छते। भारतीयभाषाणां सर्वासां जननीं संस्कृतभाषां राष्ट्रभाषां कर्तुम् अम्बेडकरस्य सुमहान् प्रयासः आसीत्। लक्ष्मीकान्तमैत्रः, टी टी कृष्णमाचारी, डाक्टर् बालकृष्णकसेकरः, प्र नजीरुद्दीन् अहमदः इत्यादयः संस्कृतं प्राशासनिकभाषां कर्तुम् उत्सुकाः आसन्। तेषां नायकरूपेण मुखरूपेण अम्बेडकरः अभूत्। व्यक्तिः यस्य कस्यचित् वंशस्य वा भवतु, संस्कृतं सर्वस्यापि भाषा इति तेषां मतम् आसीत्। हिन्दीसदृशीं प्रान्तीयभाषां यदि राष्ट्रभाषां करिष्यामः तर्हि अन्यप्रान्तीयजनाः कुप्यन्ति। संस्कृतस्य तु तादृशी समस्या नास्ति। संस्कृतस्य मान्यतां संरक्ष्य भारतस्य प्राचीनसंस्कृतिं वयम् आदरेण पश्यामः इति सन्देशः जगते दातव्यः। तेन उज्ज्वलस्य भविष्यस्य निर्माणं भविष्यति इति लक्ष्मीकान्तमैत्रः अवदत्। तस्मिन् समये अम्बेडकर लक्ष्मीकान्तयोः सम्भाषणं संस्कृतभाषया निरर्गलतया प्रवृत्तम्। एषा वार्ता तदानीन्तनपत्रिकासु प्रकाशिता, परन्तु अयं प्रस्तावः नाङ्गीकृतः। अष्टमपरिच्छेदे भारतीयभाषासु अन्यतमा इति स्थानमात्रं संस्कृताय दत्तम्। संस्कृतराष्ट्रभाषाप्रस्तावस्य विरोधं कृतवतः बी पी मौर्यस्य अनन्तरकाले पश्चात्तापः जातः। तदनन्तरकाले पद्मश्रीः चमूकृष्णशास्त्रिवर्येण सह चर्चायाः अवसरे बी पी मौर्यः इदमुक्तवान् यत् तस्मिन् समये मया अकारणः विरोधः संस्कृतस्य कृतः इति। अनेके विदेशीयविद्वांसः समृद्धां संस्कृतभाषां विहाय किमर्थम् अन्यां भाषां राष्ट्रभाषात्वेन अङ्गीकृतवन्तः इति प्रश्नं मां बहुधा पृष्टवन्तः, तेन इदानीम् अपि लज्जे इति। अम्बेडकरस्य संस्कृतप्रेमविषये बहवः न जानन्ति। अस्मिन् अम्बेडकर जयन्त्युत्सवे संस्कृत अनुरागिणः अम्बेडकरं प्रति कार्तज्ञं वितरामः।